हरिः ॐ मा छन्दः प्रमाछन्दः प्रतिमा छन्दो अस्त्रीवयश्छन्दः पङ्क्तिश्छन्दः उष्णिक्छन्दो बृहत्तिश्छन्दो नुष्टुप्छन्दो विराटछन्दो गायत्री छन्दस्तिष्ठुपछन्दो जगति छन्दः प्रथवी छन्दो अन्तरिक्षन्दो द्योश्छन्दः समाश्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मनश्छन्दः कृषिश्छन्दो हिरण्यछन्दो गोश्छन्दो जाछन्दो स्ववश्छन्दो हरिः ॐ गणानन् त्वां गणपतिगं हवामहे प्रियाणं त्वां प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे वसो मम आमजानि गर्भधमा त्वमजासि गर्भदम् गायत्रीष्णुकनुष्टुपङ्क्त्या सह बृहत्तिष्णुककुप्सूचिभिः शम्यन्तु त्वा द्विपदा ज्यास्थतुष्पदा त्रिपदा ज्यास्थ खट्पदा विच्छन्दा याश्च सछन्दा शूचिभिः शम्यन्तु त्वा सहस्तोमः सह छन्दस आवृतः स प्रमारिकायः सप्त देव्याः पूर्वेखां पन्ता मनुदृश्य धीरा अन्वले वीरे गत्यो न रश्मीन् जज्जाग्रतो दूरमुदैति देवं तदुसुप्तस्य तथा वेति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदते कुधीरा यत्पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तो यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरनन्तमृतं प्रजासु यस्मान्न रीते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तो येनेदं भूतं भुवनं भविष्यत्परिग्रहीतं न तेन सर्वम् येन यज्ञस्तायते सप्त होता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋच सामयज्ञो वंशि यस्मिन् प्रतिष्ठिता रथनाभाविवारः यस्मिंश्चत्वं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवयन्मनुष्याने नीयते अभिशुभिर्वाजिन इव प्रतिष्ठितं यदजिरं जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ